ॐ श्री गणेशाय नमः। अथ श्री हनुमद्स्तोत्रम्। शृणुदेवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमम्। तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेमा मय्यज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कौसलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुम् हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्ता माञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरिशान्तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतशी पुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणां मालामन्त्रात्मकं देवं त्रिवर्णं चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम् त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वे संस्तुतं प्रणमाम्यहम् शृणुदेवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमम् तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेमा मय्यज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कौसलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुम् हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्ता माञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरिशान्तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं
नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतशी पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकम् द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणां मालामन्त्रात्मकं देवं त्रिवर्णं चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम् त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वे संस्तुतां प्रणमाम्यहम् शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्कासं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेमा मय्यज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कौसलेन्द्रधारिणं मूर्तिर्त्रयात्मकं वीरं महाशौर्यं महाहनुम् हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्ता माञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्कासं सर्वलङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरीशां तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतशी पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकम् द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणां मालामन्त्रात्मकं देवं त्रिवर्णं चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम् त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वे संस्तुतां प्रणमाम्यहम् शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्कासं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेमा मय्यज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कौसलेन्द्रधारिणं मूर्तिर्त्रयात्मकं वीरं महाशौर्यं महाहनुम् हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्ता
माञ्जनेयं नमाम्यहम् पञ्चाक्षरस्थितं देवां नीलनीरदसन्निभां पूजितां सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्कासं सर्वलङ्कारभूषितां षडक्षरयुतं देवां नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरीशां तं सुरार्चितां सुन्दरास्याब्जसंयुक्तां त्रिनेत्रां तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतशीपुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणां मालामन्त्रात्मकं देवं त्रिवर्णं चतुर्भुजां पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम् त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वे संस्तुतां प्रणमाम्यहम् शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्कासं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेमा मय्यज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कौसलेन्द्रधारिणं मूर्तिर्त्रयात्मकं वीरं महाशौर्यं महाहनुम् हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्ता माञ्जनेयं नमाम्यहम् पञ्चाक्षरस्थितं देवां नीलनीरदसन्निभां पूजितां सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्कासं सर्वलङ्कारभूषितां षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरीशां तं सुरार्चितं सुन्दरास्याब्जसंयुक्तां त्रिनेत्रां तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतशीपुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणां मालामन्त्रात्मकं देवं त्रिवर्णं चतुर्भुजां पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम् त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वे संस्तुतां प्रणमाम्यहम् शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्कासं
नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेमा मय्यज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कौसलेन्द्रधारिणं मूर्तिर्त्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्ता माञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरिशान्तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतशीपुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणां मालामन्त्रात्मकं देवं त्रिवर्णं चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहं त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वे संस्तुतां प्रणमाम्यहं शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्काशं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेमा मय्यज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कौसलेन्द्रधारिणं मूर्तिर्त्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्ता माञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्काशं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरिशान्तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतशीपुष्पसङ्काशं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं
हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणां मालामन्त्रात्मकं देवं त्रिवर्णां चतुर्भुजां पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम् त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वे संस्तुतां प्रणमाम्यहम् शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमम् तप्तहाटकसङ्कासं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेमा मय्यज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कौसलेन्द्रधारिणं मूर्तिर्त्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्ता माञ्जनेयं नमाम्यहम् पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्कासं सर्वालङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरीशां तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतशी पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणां मालामन्त्रात्मकं देवं त्रिवर्णां चतुर्भुजां पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम् त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वे संस्तुतां प्रणमाम्यहम् शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमम् तप्तहाटकसङ्कासं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेमा मय्यज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कौसलेन्द्रधारिणं मूर्तिर्त्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्ता माञ्जनेयं नमाम्यहम् पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्कासं सर्वालङ्कारभूषितं षडक्षरयुतं देवं
नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरीशां तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतशी पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणां मालामन्त्रात्मकं देवं त्रिवर्णं चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम् त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वे संस्तुतां प्रणमाम्यहम् शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्कासं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेमा मय्यज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कौसलेन्द्रधारिणं मूर्तिर्त्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्ता माञ्जनेयं नमाम्यहम् पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्कासं सर्वलङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरीशां तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतशी पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणां मालामन्त्रात्मकं देवं त्रिवर्णं चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम् त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वे संस्तुतां प्रणमाम्यहम् शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्कासं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेमा मय्यज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कौसलेन्द्रधारिणं
मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्ता माञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्कासं सर्वलङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरिशान्तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतशी पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणां मालामन्त्रात्मकं देवं त्रिवर्णं चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहं त्रयोदशाक्षरहितं सीतादुःखनिवारणं सुरासुरगणैः सर्वे संस्तुतां प्रणमाम्यहम् शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमं तप्तहाटकसङ्कासं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलं मौञ्जीकौपीनकं हेमा मय्यज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कौसलेन्द्रधारिणं मूर्तित्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्ता माञ्जनेयं नमाम्यहं पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्कासं सर्वलङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरिशान्तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतशी पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणां मालामन्त्रात्मकं देवं त्रिवर्णं चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहं त्रयोदशाक्षरहितं
सीता दुःखनिवारणं सुरासुरगणैः सर्वे संस्तुतां प्रणमाम्यहम् शृणु देवी प्रवक्ष्यामि स्तोत्रं सर्वसुखावहं सर्वकामप्रदं नृणां हनुमत्स्तोत्रमुत्तमम् तप्तहाटकसङ्कासं नानापुष्पविराजितम् उद्यद्बालार्कवदनं त्रिनेत्रं कुण्डलोज्ज्वलम् मौञ्जीकौपीनकं हेमा मय्यज्ञोपवीतिनं पिङ्गलाक्षं महाकायं टङ्कौसलेन्द्रधारिणं मूर्तिर्त्रयात्मकं वीरं महाशौर्यं महाहनुं हनुमन्तं वायुसूनुं नमामि ब्रह्मचारिणं त्रिवर्णाक्षरमन्त्रस्थं जपाकुसुमसन्निभं नानाभूषणसंयुक्ता माञ्जनेयं नमाम्यहम् पञ्चाक्षरस्थितं देवं नीलनीरदसन्निभं पूजितं सर्वदेवस्तु राक्षसारिं नमाम्यहम् अचलद्युतिसङ्कासं सर्वलङ्कारभूषितं षडक्षरयुतं देवं नमामि ब्रह्मचारिणं सप्तवर्णमयं देवं हरीशां तं सुरार्चितं सुन्दरास्याब्जसंयुक्तं त्रिनेत्रं तं नमाम्यहम् अष्टादशाधिपं देवं हेमवर्णं महातनुं नमामि जगतां वन्द्यं लङ्काप्रसाददाहनम् अतशी पुष्पसङ्कासं दशवर्णात्मकं विभुं जटाधरं चतुर्बाहुं नमामि कपिनायकं द्वादशाक्षरमन्त्रस्य नायकं कुन्तधारिणं हेमवर्णलसत्कायं भजे सुग्रीवमन्त्रिणां मालामन्त्रात्मकं देवं त्रिवर्णं चतुर्भुजं पाशाङ्कुशधरं देवं कपिवर्यं नमाम्यहम् त्रयोदशाक्षरहितं सीता दुःखनिवारणं सुरासुरगणैः सर्वे संस्तुतां प्रणमाम्यहम्।